साम्राट् अशोकः पाटलीपुत्रे राज्ञः बिन्दुसारस्य आरोग्यं चिन्ताजनकं जातम्। तक्षशिलास्थं सुषेणम् उज्जयिनीस्थम् अशोकं च आनेतुं प्रधानमन्त्री भटान् प्रेषितवान्। सुषेणस्य प्रयाणे विलम्बः यथा स्यात् तथा कर्तुं यशः उभे नर्तक्यौ प्रेषितवान्। उज्जयिनीम् आगतः सः ज्योतिकवेषेण आगतस्य सुषेणमित्रस्य रहस्यं भेदितवान्। अविलम्बेन प्रस्थातव्यम् इति पाटलीपुत्रतः यदा वार्ता प्राप्ता तदा ससैन्यं भवता प्रस्थातव्यम् इति वदन् यशः अशोकस्य सम्मतिं प्राप्तवान्। तदनन्तरम् अशोकः पाटलीपुत्रं प्रति गन्तुं सन्नाहं कुर्वन् एतस्याः वार्तायाः निवेदनार्थं दलपतीन् आहूतवान्। यशः आगतान् दलपतीन् उक्तवान्, मित्राणि, अस्माभिः जागरूकतया कर्तव्यं निर्वोढव्यम् अस्ति। अस्माकं कार्यमेव मगधसाम्राज्यस्य भविष्यं निर्णेष्यति। चन्द्रगुप्तमौर्येण स्थापितं साम्राज्यं पश्यताम् अस्माकं नाशदशां गच्छेत् उत विकासं प्राप्नुयात् इति निर्णेतव्यम् अस्ति इदानीम् इति। मगधसाम्राज्येन कीदृशी कष्टस्थितिः सम्मुखीकरणीया आपतिता? अस्माकं शत्रुः कः इति पृष्टवान् सेनाधिपतिः। मित्राणि, वयं बाह्यशत्रुभिः सह बहुधा युद्धं कृतवन्तः स्याम, किन्तु इदानीं युद्धं न बाह्यशत्रुणा सह, अपि तु अन्तःशत्रुणा सह। स च शत्रुः अस्माकं राज्ये एव अस्ति, राजकुले एव अस्ति। स्वार्थसाधकाः केचन सहायकाः अपि सन्ति तस्य। एते अन्तःशत्रवः घोरतराः सन्ति। बाह्यशत्रोः सम्मुखीकरणार्थं धैर्यमात्रं पर्याप्तम्, किन्तु अन्तःशत्रोः सम्मुखीकरणार्थं धैर्यस्य निष्कपटराजभक्तेः च आवश्यकता अस्ति। प्रकृतम् अनुसराम। अस्माकं चक्रवर्तिनः आरोग्यं नितरां क्षीणम् अस्ति। कस्मिंश्चित् अपि क्षणे तस्य दिवङ्गतिः सम्भवेत्। तदनन्तरं सिंहासनस्य आरोहणं कः कुर्यात्? एतद्विषये भवताम् आशयः कः इति पृष्टवान् यशः। क्षणकालस्य मौनस्य अनन्तरम् उक्तवान् कश्चन दलपतिः, युवराजस्य सुषेणस्य राज्याभिषेकः करणीयः इति महाराजेन निर्णीतम् इति श्रूयते, किन्तु तथा न भवेत् इति भावयामः वयम् इति। किमर्थं तथा भावयन्ति भवन्तः इति पृष्टवान् यशः। स्पष्टोक्त्यर्थं क्षन्तव्यः अहम्। युवराजः सुषेणः दुष्टः अविवेकी चापि। पूर्वं कश्चन सैनिकः तस्य अङ्गरक्षकत्वेन नियुक्तः आसीत् मया। कदाचित् काकविष्टा युवराजस्य उपरि पतिता। ततः क्रुद्धः युवराजः तस्य सैनिकस्य मरणदण्डं विहितवान्। एतादृशः शीघ्रकोपी अविवेकी यदि राजा भवेत् तर्हि प्रजानां महती दुर्गतिः भवेत् इति उक्तवान् सः दळपतिः। एवं तर्हि कः राज्यस्य उत्तराधिकारी भवेत् इति पृष्टवान् यशः। कः अन्यः ऋते अशोकात्? सिंहासनारोपणार्थम् अपेक्षिताः सर्वाः योग्यताः सन्ति एव तस्य। अतः सः एव मगधसाम्राज्यस्य महाराजः भवेत् इति उक्तवान् सः दळपतिः। अन्ये सर्वे उत्साहस्वरम् उत्पादयन्तः तस्य कथनं समर्थितवन्तः। भवता कथनं न्याय्यम् इति अहम् अपि अवगच्छामि। यद्यपि युवराजस्य अशोकस्य सिंहासनारोपणं न्याय्यम् अस्ति, तथापि तदर्थं स्थितः मार्गः न निष्कण्टकः। वस्तुतस्तु खड्गबलेन अस्माभिः मार्गः निर्मातव्यः अस्ति। तदर्थं धैर्यं, साहसं, त्यागः इत्यादयः आवश्यकाः। प्राणान् पणीकृत्य अपि युद्धं करणीयं भवेत्। प्राणपणीकरणार्थं किं सिद्धाः भवन्तः इति पृष्टवान् यशः। युवराजार्थं
मगधसाम्राज्यस्य हितार्थं च प्राणपणीकरणम् अस्माकं सन्तोषाय एव इति उक्तवन्तः सर्वे दलपतयः। अत्रान्तरे युवराजः अशोकः तत्र आगतः। मगधसाम्राज्यस्य भावी महाराजः अशोकवर्यः जयतात् इति जयकारं कृतवान् सेनाधिपतिः। सर्वे दलपतयः युवराजं नमस्कृतवन्तः। इतः परं क्षणमात्रस्य अपि विलम्बः न करणीयः। अत्र कैः स्थातव्यम् इति सेनाधिपतिः एव निश्चयं करोतु। अत्र स्थिताः दलपतयः जागरूकतया राजभवनं रक्षेयुः। अन्ये सर्वे सैन्येन सह पाटलीपुत्रं प्रति प्रयाणं कुर्युः इति आदिष्टवान् यशः। दलपतयः सर्वे हस्तम् उन्नीय अङ्गीकारं सूचितवन्तः। मित्राणि, पितामहेन स्थापितस्य एतस्य साम्राज्यस्य संरक्षणार्थं भवन्तः यत् साहाय्यम् आचरन्तः सन्ति तत् कदापि न विस्मरामि इति उक्तवान् अशोकः। प्रभो, महाराजः भगवतः पादमूलं श्रितवान् इति वदन् कश्चन सैनिकः अन्तः आगतवान्। प्रकोष्ठे ग्रीक्मणिभ्यां सह उपविश्य मद्यपाने मग्नः सुषेणः मुखम् उन्नीय तं सैनिकम् असन्तोषेण दृष्टवान्। सुषेणस्य पुरतः पीठे कान्तियुक्तं रत्नं विराजमानम् आसीत्। एषा वार्तानीता यत् तदर्थम् एतत् अपूर्वं रत्नं मया उपायनरूपेण दीयते इति भावयति वा भवान्? अन्तः आगमनार्थं भवते कः मूर्खः अनुमतिं दत्तवान्? इति कोपेन पृष्टवान् सुषेणः। अनुज्ञा तु भवता एव दत्ता आसीत् प्रभो। प्रधानमन्त्रितः या कापि वार्ता आगता चेत् अचिरात् एव अन्तः आगत्य सा निवेदनीया इति भवता एव सूचितम् आसीत् इति उक्तवान् पार्श्वस्थः आत्ममार्गदर्शकः सुबाहुः। एवम् इति उक्त्वा क्षणकालस्य अनन्तरं पृष्टवान् सुषेणः, किं मम पिता दिवङ्गतः इति। आम् प्रभो, पाटलीपुत्रतः प्रधानमन्त्रिणा तथा वार्ता प्रेषिता अस्ति इति उक्तवान् सुबाहुः। प्रधानमन्त्री, अहं यदा पट्टाभिषक्तः भविष्यामि तदा तं प्रधानमन्त्रिणं भल्लातकं कासारे मज्जयिष्यामि इति वदन् सुषेणः उत्थाय ग्रीक् वणिजौ उद्दिश्य अस्तु पुनर्मिलावतावत् इति उक्तवान्। तयोः वणिजोः दृष्टिः पीठस्थे रत्ने लग्ना आसीत्। तक्षशिलायां वाणिज्यं कर्तुम् अनुमतिः प्राप्येत इति विचिन्त्य ताभ्यां तत् उपायनीकृतम् आसीत्। किन्तु अनुमतिपत्रं न प्राप्तम् आसीत् एतावता अपि। अतः चिन्ताक्रान्तौ आस्तां तौ। सुषेणः तत् रत्नं स्वीकृत्य अन्यानि अपि रत्नानि गृहीत्वा पुनः आगच्छन्तो भवन्तः। तदा तक्षशिलायां समग्रे मगधसाम्राज्ये चापि वाणिज्यं कर्तुम् अनुमतिं दास्यामि इति मन्दहासपूर्वकम् उक्तवान्। वणिजौ मौनेन तत्रैव स्थितवन्तौ। मया उक्तम् अवगतं खलु इति पृष्टवान् सुषेणः। भवतः पट्टाभिषेकः निर्विघ्नं प्रचलतु इति आशास्महे वयम् इति उक्तवन्तौ तौ वणिजौ। तदर्थम् एव अहम् इदानीं पाटलीपुत्रं प्रति प्रस्थितवान् अस्मि। सुबाहो, दलपतीन् सर्वान् अत्र आह्वयतु। अङ्गरक्षकैः सह गमनं पर्याप्तम् उत सैन्येन सह गन्तव्यम् इति चिन्तयन् अस्मि अहम् इति उक्तवान् सुषेणः। ससैन्यं गमनम् एव वरम् इति ध्वनिः पृष्ठभागतः श्रुतः। सुषेणः परिवृत्य दृष्टवान्। तत्र सः पाटलीपुत्रवासिनं गूढचरं दृष्टवान्। सः गूढचरः वेगेन श्वासोच्छ्वासं कुर्वन् आसीत्। किमर्थं श्वासोच्छ्वासः एवं सवेगम्? का एषा त्वरा भवतः इति पृष्टवान् सुषेणः। प्रभो, अहम् इदानीं पाटलीपुत्रतः आगच्छन् अस्मि। प्रमुखा वार्ता आनीता अस्ति मया। युवराजः अशोकः एतावता एव पाटलीपुत्रं प्राप्नुवन् अस्ति इति उक्तवान् सः गूढचरः।
असम्बद्धं मा प्रलपतु भवता यस्य नामग्रहणं कृतं सः तु उत्थातुम् अपि अशक्नुवन् मांसपिण्डम् इव उज्जयिन्यां पतितः अस्ति इति उक्तवान् सुषेणः। प्रभो, अश्वम् आरुह्य ससैन्यं गच्छन्तं तम् अहं प्रत्यक्षं दृष्टवान् अस्मि इति उक्तवान् गूढचरः। सत्यम् एतत्? इति आश्चर्येण पृष्टवान् सुषेणः। मम वचनम् असत्यम् इति प्रमाणितं भवति चेत् भवान् माम् अपि जले पातयितुम् अर्हति इति उक्तवान् गूढचरः। एवं तर्हि ताभ्यां नर्तकीभ्याम् अहं किं वञ्चितः? काः तत्र? ते नर्तक्यौ आनयतु अत्र इति कोपेन उक्तवान् सुषेणः। ते कुत्र स्तः? इति पृष्टवान् सुबाहुः। तत् कथम् अहं जानामि? मत्तः पारितोषिकं प्राप्य ते गतवत्यौ। अत्रैव नगरे कुत्रापि ते स्याताम्। अस्माकं सैनिकाः किं तयोः अन्वेषणं कर्तुं न शक्नुवन्ति? इति पृष्टवान् सुषेणः। अत्रान्तरे अपरः गूढचरः आगत्य सुषेणं नमस्कृतवान्। सः उज्जयिनीतः आगतवान् आसीत्। तं दृष्ट्वा सुषेणः पृष्टवान्, युक्ते समये आगतः भवान् अशोकः पाटलीपुत्रं प्रति प्रस्थितवान् अस्ति इति निवेदयितुं खलु भवान् अत्र आगतवान् इति। आम्, एषा वार्ता भवता मम आगमनात् पूर्वम् एव प्राप्ता इति तु सन्तोषस्य विषयः। अशोकः पाटलीपुत्रं प्रति यदा प्रस्थितः तदा अहम् उज्जयिनीतः प्रस्थितः इति उक्तवान् गूढचारः। धिक्ते नर्तक्यौ, किम् अशोकः पार्श्ववायुपीडग्रस्तः न जातः इति आश्चर्येण पृष्टवान् सुषेणः। पार्श्ववायुपीडा सर्वथा नास्ति तस्य। अशोकः तु पूर्वं यथा आसीत् ततोऽपि दृढकायः आरोग्यवान् च अस्ति। अश्वम् आरुह्य गच्छन् सः मया प्रत्यक्षं दृष्टः इति उक्तवान् गूढचारः। एवं तर्हि ते नर्तक्यौ मां वञ्चितवत्यौ। धिक्ते ते गृहीत्वा छित्त्वा शकलीकृत्य क्षिपन्तु। शृगालशुनकादयः गृध्रान्दयः च खादन्तु नाम, अथवा सजीवं दाहन्तु ते, शिरच्छेदं वा कुर्वन्तु इति उद्वेगेन उक्तवान् सुषेणः। सूर्यास्तसमयः आसन्नः। राज्ञः बिन्दुसारस्य भौतिकं शरीरं नदीतीरं प्रति आनीतम्। तस्य षट्पुत्राः तत्रैव आसन्। राज्ञः चितायाः अग्निस्पर्शं कः कुर्यात् इत्येषः निर्णयः इतोपि न कृतः आसीत्। षड् अपि पुत्राः युगपत् तत्कार्यं कर्तुम् अर्हन्ति खलु इति प्रधानमन्त्रिणम् उक्तवान् सेनाधिपतिः। प्रधानमन्त्री राजपुरोहितं पृष्टवान्, अग्निस्पर्शकालः सन्निहितः किम् इति। तदर्थम् इतोपि घण्टात्मकः कालः अवशिष्टः इति उक्तवान् राजपुरोहितः। अशोकः नगरसमीपम् आगतः अस्ति इति वार्ता प्राप्ता अस्ति मया। सुषेणः अनुपस्थितः चेत् अशोकेन एव अग्निस्पर्शावकाशः प्राप्यते। अतः अशोकः एव अग्निस्पर्शः करोतु इति अहं भावयामि इति उक्तवान् प्रधानमन्त्री। आम्, तदेव धर्मसम्मतं, व्यवहारसम्मतं, प्रजासम्मतं च इति उक्तवान् राजपुरोहितः। अहो, युवराजः अशोकः उपस्थितः एव इति उक्तवन्तः दूरस्थाः जनाः। युवराजः अशोकः जयतत् इति जयघोषं कुर्वन्तः ते। एतत् श्रुत्वा षड् अपि राजकुमाराः मौनेन ततः दृश्याः जाताः। अल्पे एव काले दूरे कोलाहलः, हाहाकारः च श्रुतः। किं तत्र प्रचलति इति पृष्टवान् प्रधानमन्त्री। षण्णां राजकुमाराणाम् आज्ञां पालयन्तः केचन सैनिकाः अशोकस्य आगमनं निवारयन्तः सन्ति। अशोकसैनिकाः तैः सह युद्धं कुर्वन्तः दृश्यन्ते इति धावन् आगत्य उक्तवान् कश्चन प्रासादरक्षकः अधिकारी। हा हन्त! एतादृशे अपि अवसरे कोऽयं राजकुमाराणां कलहः! सर्वं विचित्रम्।
इति सखेदम् उक्तवान् राजपुरोहितः। सेनाधिपतितः उन्नते स्थाने तिष्ठन् उच्चस्वरेण, अस्माकं सैनिकेषु कोऽपि अशोकस्य आगमने प्रतिरोधं न कुर्यात्। यः तथा करोति सः शिरच्छेदनं दण्ड्यते इति आज्ञापितवान्। राजकुमाराः तावत् उत्कोचदानेन कांश्चन दलपतीन् पूर्वम् एव वशीकृतवन्तः आसन्। दलपतिपक्षाः समर्थकाः केचन सैनिकाः अशोकस्य आगमने विरोधं कुर्वन्तः आसन्। अशोकम् अनुसृत्य महती सेना आगच्छन्ती अस्ति इति वराकाः ते न जानन्ति स्म। यः युवराजस्य अशोकस्य विरोधं करोति तं निर्दयं मारयन्तु भवन्तः इति सैनिकान् आज्ञापितवान् यशः। युवराजः अशोकः येन केनचित् वा प्रयत्नेन रक्षणीयः एव इति अहम् अस्मत्सैनिकान् सर्वान् आज्ञापयन् अस्मि इति उच्चस्वरेण उक्तवान् सेनाधिपतिः। ते षड् राजकुमाराः सुषेणस्य आगमनं निरीक्षमाणाः सन्ति। अशोकः तेभ्यः न रोचते इति अहं जानामि स्म, किन्तु एतादृशे अवसरे एवम् अविवेककृत्यं कुर्युः इति तु सर्वथा न जानामि स्म इति उक्तवान् प्रधानमन्त्री। दहनसंस्कारकालः तु सन्निहितः। इदानीं किं वा करणीयम् इति तु न ज्ञायते इति उक्तवान् राजपुरोहितः। अत्रान्तरे तत्र उपस्थितः अभवत् अशोकः। स्वागतं युवराजस्य। एतस्मिन् समये भवता एतादृशी स्थितिः सम्मुखीकरणीया अभवत् यत् तदर्थं विषीदामि। सुदैवात् भवान् निरपायः सन् अत्र उपस्थितः यत् तत्तु महता सौभाग्याय इति उक्तवान् प्रधानमन्त्री। पितुः चितायाम् अग्निस्पर्शं करोतु भवान् इति अशोकं सूचितवान् राजपुरोहितः। अल्पे एव काले दहनसंस्कारः यथाविधि सम्पन्नः। सिंहासनं कदापि रिक्तं न तिष्ठेत्। यः चितायाम् अग्निस्पर्शं कृतवान् सः एव सिंहासनस्य उत्तराधिकारी भवेत्। अद्य रात्रौ एव भवतः पट्टाभिषेकः भवतु। तदर्थं सर्वः सन्नाहः कृतः अस्ति इति अशोकम् उक्तवान् प्रधानमन्त्री। अहं शासनभारं स्वीकरोमि इदानीम् एव, किन्तु पट्टाभिषेकः मास्तु इदानीम्। अधिकारिणः, राजप्रमुखाः, सामन्ताः, सर्वाः प्रजाः च मम सिंहासनारोपणम् इच्छन्ति उत न इति ज्ञातव्यं खलु मया आदौ एव इति उक्तवान् अशोकः गम्भीरस्वरेण। उन्नतं लक्ष्यम् अभिव्यञ्जयति एतानि भवदीयानि वाक्यानि इति उक्तवान् प्रधानमन्त्री। अशोकं मारयितुम् उद्युक्ताः सर्वे घण्टाभ्यन्तरे यमलोकातिथयः जाताः। ते षट् राजकुमाराः अपि मरणं प्राप्तवन्तः आसन् एतस्मिन् युद्धे। प्रासादे शोकछाया प्रसृता। प्रासादस्थानां सर्वेषां मुखात् दुःखाश्रूणि निर्गतानि अनुवर्तते।